प्रार्थनाश्लोकेन आरम्भं करोमि। वेदवेद्ये परे पुंसि जाते दशरथात्मजे वेदः प्राचेतसादासीत् साक्षाद् रामायणात्मना कूजन्तं राम रामेति मधुरं मधुराक्षरम् आरुह्य कविता शाखां वन्दे वाल्मीकिकोकिलम्। तत्र षट्चत्वारिंशत् श्लोकसङ्ख्या तावत्पर्यन्तं वयं पठितवन्तः। तत्र अयोध्यानगरी कीदृशी भवेत्, कोसलस्य जनपदः कीदृशः भवेत्, अथवा एतावत्पर्यन्तं कथम् आसीत्, अग्रेपि भवता कथं तस्य पालनं करणीयं, यथास्थितिः कथं भवता संरक्षणीया इत्येतत् सर्वं रामः भरतम् उद्दिश्य वदति। अग्रे अहं तत् उद्घाटयन् अस्मि। अस्तु, अग्रिमः श्लोकः। कच्चित्तेदयिताः सर्वे कृषिगोरक्ष्यजीविनः वार्तायां साम्प्रतं ताता लोकोऽयं सुखमेधते। कच्चित्ते दयिताः सर्वे कृषिगोरक्ष्यजीविनः। कृषिजीविनः गोरक्षजीविनः, तत्र तस्मिन् काले विद्यमानं वृत्तिद्वयम् अत्यन्तं मुख्यरूपेण, अपि च राज्यस्य पोषणार्थं राज्यस्य पालनार्थम् अत्यन्तम् अपेक्षितमासीत्, अत्यन्तम् अनिवार्यं, तथा च समग्रस्य राज्यस्य निर्वहणे अत्यन्तं प्रमुखम् आसीत् कृषिः गोरक्षा च इत्येतद्वयम्। गोरक्षा इत्युक्ते पशुपालनं, पशूनां पालनं। तत्र गौः इत्युक्ते केवलं गौः इति न, तत्र गावः, महिषाः, अजाः, मेषाः इत्येवं तत्र येषां प्राणिनां पालनं कुर्वन्ति तेषां रक्षा अथवा तेषां पालनं, तथैव कृषिः इति एतद्वयम् अत्यन्तं मुख्यमासीत्। एतत् सर्वेषु कालेषु एतद् मुख्यमेव, परस्परं सम्बद्धमपि एतद्वयम्। ये एतत् कुर्वन्ति ते कृषिगोरक्ष्यजीविनः, कृषिं गोरक्षाञ्च ये कुर्वन्ति। अत्र गोरक्ष्य इति अस्ति, गोरक्ष्य इत्यपि भवितुमर्हति, गोरक्षा इति भवितुमर्हति। कृषिः गोरक्ष्यञ्च, एतद्वयम् अवलम्ब्य ये जीवन्ति ते कृषिगोरक्ष्यजीविनः। ते सर्वे भवतः दयिताः खलु। दयिताः इत्युक्ते प्रियाः इत्यर्थः, प्रीतिपात्राणि। ये कृषिं कुर्वन्ति, गोरक्षाञ्च कुर्वन्ति, ते सर्वे भवतः दयिताः खलु इत्युक्ते प्रीत्या भवान् तान् सर्वान् पश्यति खलु। वार्तायां साम्प्रतं तात लोकोऽयं सुखमेधते। वार्ता इत्युक्ते कृषिः, पशुपालनम् इत्येतत् सर्वं मिलित्वा वार्ता इति उच्यते। इदानीं वार्ता इति न्यूस् इत्यस्मिन् अर्थे प्रयोगः क्रियते, किन्तु अत्र वार्ता इत्यस्य तादृशः अर्थः नास्ति। अत्र वार्ता इत्यस्य अर्थः कृषिः गोरक्षा च। इतोपि तत्र एतस्य अन्यदेकं मुखं कृषि। इदानीं कृषिः क्रियते, तस्य कृषिं कृत्वा तत्र आहारस्य उत्पादनं कुर्वन्ति, ततः परं तस्य विक्रयणं करणीयं, तत्र वाणिज्यम् इत्यपि भवति। तथैव पशुपालनं क्रियते, तत्र पशोः यत् प्राप्यते, क्षीरं, दधि, घृतम् इत्यादिकं, तस्यापि विक्रयणं क्रियते, तत्रापि पुनः वाणिज्यम् इत्येतत् भवति। अतः कृषेः गोरक्षायाश्च अङ्गत्वेन तत्र वाणिज्यमपि भवति। इत्युक्ते एतत् सम्बद्धतया तत्र वाणिज्यमपि भवति। एतत् सर्वं मिलित्वा वार्ता इति उच्यते। अतः वार्तायां साम्प्रतं तात, साम्प्रतम् इत्युक्ते सम्प्रति, अस्मिन् काले। सम्प्रति, साम्प्रतम् इत्यस्य अर्थः अस्मिन् काले, अस्मिन् समये।
लोकोऽयं सुखम् एधते, अयं लोकः सुखम् एधते, सुखं वर्धते, एधते इत्युक्ते वर्धते इत्यर्थः। इत्युक्ते एतस्य लोकस्य वृद्धिः केन कारणेन भवति? वार्ताकारणेन भवति। एतस्य लोकस्य वृद्धेः मुख्यं कारणं वार्ता, कृषिः, गोरक्षा, वाणिज्यम् इत्यादिकम्। अतः एतत् सर्वं ये कुर्वन्ति ते सर्वे भवतः दयिताः स्युः, ते सर्वे भवतः प्रियाः स्युः, इत्युक्ते तेषां विषये भवतः प्रीतिः स्यात् इति। कच्चित्ते दयिताः सर्वे कृषिगोरक्ष्य जीविनः, वार्तायां साम्प्रतं तात लोकोऽयं सुखमेधते, तेषां गुप्तिपरिहारैः कच्चित्ते भरणं कृतं, रक्ष्या हि राज्ञा धर्मेण सर्वे विषयवासिनः। तेषां गुप्तिपरिहारैः, गुप्तिः इत्युक्ते पोषणं, परिहारः इत्युक्ते तेभ्यः एकन्तु तेषां यदि किमपि कष्टमस्ति चेत् कष्टस्य परिहारः इति, द्वितीयं परिहारः, तत्र परिहारः इति शब्दः उक्तः, तस्य इतोपि एकः अर्थः, अन्यः अर्थः भवति तेभ्यः यत् धनं दातव्यं तत्। सामान्यरूपेण वक्तव्यं चेत् गुप्तिः इत्युक्ते रक्षणम् इति, परिहारः इत्युक्ते तेषां समस्यायाः निवारणम् इति। एताभ्यां द्वाभ्यां, तेषां रक्षणं, तेषां समस्यानां निवारणम् इत्येतैः कच्चित्ते भरणं कृतं, त्वया तेषां भरणम् इत्युक्ते पोषणं कृतं वा? किमर्थं? रक्ष्या हि राज्ञा धर्मेण सर्वे विषयवासिनः, सर्वेपि विषयवासिनः राज्ञा धर्मेण रक्ष्याः। विषयवासिनः इत्युक्ते देशवासिनः, अत्र विषयः इत्यस्य देशः इत्यर्थः। अतः विषयवासिनः इत्युक्ते देशवासिनः, सर्वेपि देशवासिनः राज्ञा धर्मेण रक्ष्याः, धर्मेण सर्वेषां विषयवासिनां देशवासिनां रक्षा राज्ञा कर्तव्या। अतः ये तत्र वार्तायां मग्नाः इत्युक्ते ये वार्तां कुर्वन्ति इत्युक्ते ये कृषिं कुर्वन्ति, ये पशुपालनं कुर्वन्ति, ये वाणिज्यं कुर्वन्ति, तेषां गुप्तिः, रक्षणं, परिहारः, तेषां समस्यानां परिहारः एतद्द्वारा तेषां पोषणं भवता करणीयम्, एतद् भवान् कुर्वन् अस्ति खलु इति पृच्छति। तेषां गुप्तिपरिहारैः कच्चित्ते भरणं कृतं, रक्ष्या हि राज्ञा धर्मेण सर्वे विषयवासिनः, कच्चित् स्त्रियः सान्त्वयसे कच्चित्तास्ते सुरक्षिताः, कच्चिन्न श्रद्धधास्यासां, कच्चित् गुह्यं न भाषसे। कच्चित् स्त्रियः सान्त्वयसे, कच्चित् ताः ते सुरक्षिताः, कच्चित् न श्रद्धधासि आसां, कच्चित् गुह्यं न भाषसे। एतेषु विषयेषु भवान् अवधानं करोति खलु इति। किं स्त्रियः सान्त्वयसे? किं स्त्रियः सान्त्वयसे खलु? सान्त्वनम् इत्युक्ते तत्र ते सङ्कटग्रस्ताः, आपद्ग्रस्ताः चेत् तेषां परिहारः इत्युक्ते तेषाम् आपदां परिहारः, सङ्कटस्य परिहारः। सान्त्वनम् इत्युक्ते तत्र यद् आङ्ग्लभाषायां कन्सोल् इति वदन्ति तत् करोति खलु। कच्चित् स्त्रियः सान्त्वयसे, कच्चित् ताः ते सुरक्षिताः, ते इत्युक्ते त्वया इति, त्वया ताः सुरक्षिताः खलु इत्युक्ते तासां सुरक्षा व्यवस्थां भवान् कुर्वन् अस्ति खलु, त्वया ताः सुरक्षिताः खलु। कच्चित् न श्रद्धधासि आसाम्, आसामिति इयम् इति यत् इदं शब्दस्य स्त्रीलिङ्गरूपं यदस्ति, इयम्, इमे, इमाः, इमामिमे, इमाः इत्येवं तस्य षष्ठी विभक्तौ बहुवचनम्। अस्याः अनयोः आसाम्
इति इत्युक्ते आसां स्त्रीणां न श्रद्दधासि खलु तासाम् उपरि श्रद्धां न करोति खलु इत्युक्ते तासाम् उपरि विश्वासं न करोति खलु इति एतदपि वदन्नस्ति तासां रक्षणं करणीयं तासां सान्त्वनं करणीयं किन्तु तासु विश्वासः न करणीयः इत्यपि वदन्नस्ति अत्र भवत्यः बह्व्यः महिलाः सन्ति बह्वीनां भवतीनां पुरतः एतत् वक्तुं ममापि भीतिः भवति तथापि अत्र एतत् रामायणे उक्तमस्ति इति कारणेन अहं वदन्नस्मि अतः भवत्यः मयि कुपिताः मा भवन्तु एतत् वाल्मीकिना उक्तं रामेण भरतं प्रति उक्तम् अस्तु भवतु नाम इत्युक्ते तासां विषये अधिकः विश्वासः न कर्तव्यः पुनः कच्चित् गुह्यं न भाषसे गुह्यम् इत्युक्ते रहस्यं यत्किमपि रहस्यमस्ति चेत् तासां पुरतः न तद्विषये सम्भाषणं न करोति खलु इत्युक्ते रहस्यं ताभिः न ज्ञातव्यं ताभिः रहस्यं ज्ञातं चेत् तत्र तत् सर्वेपि जानन्ति तस्य प्रचारः भवति अतः यत्किमपि रहस्यम् अस्ति चेत् तासां पुरतः न भाषणीयम् एतत् सर्वं भवान् अवधानेन कुर्वन् अस्ति खलु अस्मिन् विषये भवान् जागरूकः अस्ति खलु इति पृच्छति कच्चित् स्त्रियः सान्त्वयसे कच्चित् तास्ते सुरक्षिताः कच्चिन्न श्रद्दधास्यासां कच्चित् गुह्यं न भाषसे कच्चिन्नागवनं गुप्तं कच्चित्ते सन्ति धेनुकाः कच्चिन्न गणिकाश्वानां कुञ्जराणां च तृप्यसि कच्चित् नागवनं गुप्तं नागवनम् इत्युक्ते तत्र नागशब्दस्य सर्पः इत्यर्थः नास्ति नागः इत्यस्य गजः इत्यर्थः नागः इत्यस्य सर्पः इत्यपि अर्थः अस्ति किन्तु अत्र नागशब्दस्य गजः इत्यर्थः प्रायः तस्मिन् काले गजानां कृते एकं वनम् इत्येवं भवति स्म प्रायः अतः तेषाम् इत्युक्ते यत्र गजाः स्वतन्त्रतया यत्र सञ्चरितुं शक्नुवन्ति तादृशं वनम् एवञ्च यत् नागवनम् अस्ति कच्चित् नागवनं गुप्तम् इत्युक्ते रक्षितम् इति सर्वत्रापि गुप्तं गुप्तिः इति एते शब्दाः पुनः पुनः तत्र रामायणे महाभारते च पुनः पुनः आवर्तन्ते तत्र गुप्तम् इत्युक्ते रक्षितम् इत्यर्थः गुप्तिः इत्युक्ते रक्षणम् इति गुपुरक्षणे इति धातुः गोपायति इति यत् क्रियापदमस्ति तस्य तप्रत्ययान्तं रूपं गुप्तम् इति गुप्तिः इति क्तिन् प्रत्ययान्तं रूपं रक्षणम् इति अर्थः रक्षणार्थे विद्यमानं तत् क्रियापदम् एवञ्च नागवनं गुप्तं खलु कच्चित्ते सन्ति धेनुकाः धेनुकाः इत्युक्ते धेनवः गावः पर्याप्तप्रमाणेन सन्ति खलु कच्चिन्न गणिकाश्वानां कुञ्जराणां न तृप्यसि गणिकाश्वानां कुञ्जराणां गणिकाः अश्वाः कुञ्जराश्च गणिकाः इति तत्र गणिका इति शब्दस्य प्रसिद्धः अर्थः भवति वेश्या इति किन्तु अत्र गणिका इत्यस्य वेश्या इत्यर्थः नास्ति गणिकाः इत्युक्ते स्त्रीगजाः इत्यर्थः गजा अथवा गजानां स्त्रियः इति वा वक्तुं शक्यते तेषां तासाम् इत्युक्ते गणिकानां गजस्त्रीणां संख्या पर्याप्तप्रमाणेन अस्ति खलु पुनः अश्वाः पर्याप्तप्रमाणेन सन्ति खलु कुञ्जराः इत्युक्ते गजाः पुमांसः गजाः यथा आङ्ग्लभाषायां वक्तव्यं चेत् मेल् एलिफेण्ट् इति गणिका इत्युक्ते फीमेल् एलिफेण्ट्
एतेषां सर्वेषामपि प्राणिनां संख्या पर्याप्तप्रमाणेन अस्ति खलु इत्युक्ते एतेषां विषये भवतः कदापि तृप्तिः न दर्शनीया। अत्र एतावन्तः सन्ति पर्याप्ताः इति भवता न चिन्तनीयम्। एतासां संख्या सर्वदापि वर्धनीया। अधिकसंख्यया अश्वाः भवेयुः, गजाः भवेयुः। अतः एतेषां प्राणिनां संख्याविषये भवता कदापि तृप्तिः न दर्शनीया। सर्वदापि एतेषां प्राणिनां संख्या वर्धनीया इति वदति। कच्चिन्नागवनं गुप्तं कच्चित्ते सन्ति धेनुकाः कच्चिन्न गणिकाश्वानां कुञ्जराणां न तृप्यसि। अनन्तरं कच्चिद्दर्शयसे नित्यं मानुषाणां विभूषितम् उत्थायोत्थाय पूर्वाह्णे राजपुत्रमहापथे। राजपुत्र इति तस्य सम्बोधनं करोति। हे राजपुत्र, कच्चित् दर्शयसे नित्यं मानुषाणां विभूषितं। मानुषाणाम् इत्युक्ते प्रजाजनानां, प्रजाजनाः ये सन्ति तेषां पुरतः आत्मानं विभूषितं। विभूषितम् इत्युक्ते अलङ्कृतम् इति। अलङ्कृतं कम्? आत्मानमेव। इत्युक्ते स्वयम् अलङ्कारं कृत्वा भवान् जनानां पुरतः गत्वा भवतः दर्शनं ददाति खलु। कच्चित् दर्शयसे नित्यं मानुषाणां विभूषितम् आत्मानं सर्वान् दर्शयति खलु। नित्यम् इत्युक्ते प्रतिदिनं, सर्वदा। कदा दर्शनीयम् इत्युक्ते उत्थायोत्थाय पूर्वाह्णे राजपुत्रमहापथे। उत्थायोत्थाय इत्युक्ते उत्थानानुक्षणम् इत्यर्थः, किन्तु तेन सह पूर्वाह्णे इत्यपि उक्तम्। इत्युक्ते आहत्य प्रातःकाले इति। पूर्वाह्णः इत्युक्ते तत्र दिनस्य पूर्वभागः इत्यर्थः। मध्याह्नः इत्युक्ते दिनस्य मध्यभागः। मध्याह्नात् पूर्वं यः भागः भवति सः पूर्वाह्णः। इत्युक्ते तत्र प्रातःकाले इति सामान्यरूपेण स्वीकर्तुं शक्यते। एवं पूर्वाह्णे आत्मानम् अलङ्कृत्य जनानां पुरतः गत्वा तेभ्यः दर्शनं ददाति खलु। इत्युक्ते एतत् राज्ञा करणीयम् इति वदन्नस्ति सः। कुत्र? महापथे। महापथे इत्युक्ते राजमार्गे। तत्र मुख्यमार्गाः, प्रधानमार्गाः ये सन्ति तेषु मार्गेषु सञ्चारः करणीयः भवता। तेषु मार्गेषु भवता गन्तव्यम्। तत्र जनेभ्यः प्रजाभ्यः दर्शनं दातव्यम्। एतत् कुर्वन् अस्ति खलु इति। कच्चिद्दर्शयसे नित्यं मानुषाणां विभूषितम् उत्थायोत्थाय पूर्वाह्णे राजपुत्रमहापथे। कच्चिन्न सर्वे कर्मान्ताः प्रत्यक्षास्ते विशङ्कया सर्वे वा पुनरुत्सृष्टा मध्यमेवात्र कारणम्। तत्र मध्यमे वात्र इति अस्ति, मध्यम् एव अत्र इति प्रायः भवेत्, तदानीम् अन्वयः सम्यक् भवति। अत्रस्मिन् मुद्रणे मध्यमे वात्र, मध्यमे वा अत्र इत्यपि एतस्य विच्छेदः कर्तुं शक्यते। मध्यमे इति एकं पदं, मध्यमशब्दस्य सप्तम्यन्तं रूपं मध्यमे। अनन्तरं वा अत्र एवमपि अत्र स्वीकर्तुं शक्यते, किन्तु तात्पर्यं यदि सङ्गच्छेत तर्हि मध्यम् एव अत्र इति कृतं चेत् सम्यक् स्यात्। तत्र किं वक्तुम् इच्छति सः इत्युक्ते कच्चित् न सर्वे कर्मान्ताः प्रत्यक्षास्ते विशङ्कया सर्वे वा पुनरुत्सृष्टाः। कर्मान्ताः इत्युक्ते कर्मकराः। कर्मकराः इत्युक्ते तत्र विभिन्नकर्मसु ये भवता नियुक्ताः ते। कर्माणि तु
यानि कान्यपि भवितुमर्हन्ति। यस्मिन् यस्मिन् कर्मणि ये ये भवता नियुक्ताः ते भवन्ति कर्मान्ताः, कर्मकराः इति तात्पर्यम्। एवञ्च सर्वेपि कर्मान्ताः कर्मकराः ते अभिशङ्कया प्रत्यक्षाः। अभिशङ्कया इत्युक्ते तत्र अभिशङ्कया प्रत्यक्षाः न खलु इति। कच्चित् न सर्वे कर्मान्ताः प्रत्यक्षास्तेऽपि शङ्कया इत्युक्ते ते अभिशङ्कया तव पुरतः प्रत्यक्षाः न भवन्ति खलु इति अत्र तात्पर्यम्। अभिशङ्कया इत्युक्ते तत्र केनापि संकोचेन विना। विशङ्का इत्युक्ते तत्र सन्देहः, तत्र राज्ञः पुरतः गन्तव्यं वा न वा इत्येवं सन्देहः। सः सन्देहः एव विशङ्का इति। अभिशङ्कया इत्युक्ते तादृशसन्देहेन विना इत्युक्ते यदा कदापि यदा ते इच्छन्ति तदा। इदानीं राजा किं कुर्वन् स्यात् अथवा इदानीम् अहं तत्र गन्तुं शक्नोमि वा न वा इति चिन्तनम् अकृत्वा यदा ते इच्छन्ति तदा भवतः पुरतः ते प्रत्यक्षाः भवन्ति वा तथा ते भवतः पुरतः प्रत्यक्षाः न भवेयुः इति वदति अत्र। यथा ते यदा ते इच्छन्ति, यथा ते इच्छन्ति, यत्र ते इच्छन्ति तथा तदा तत्र ते भवतः पुरतः आगन्तुं न शक्नुयुः। इत्युक्ते भवान् तथा सुलभः न भवेत्, तथा भवान् अतीव अनायासेन अवैलेबल न भवेत् इति। किमर्थम् इति चेत् एवं कृतं चेत् भवतः विषये तेषाम् अनादरः भवति। अस्तु, एतं वयं यदा कदापि द्रष्टुं शक्नुमः, यदा कदापि एतस्य पुरतः गत्वा वयं यत्किमपि वक्तुम् इच्छामः तद् वक्तुं शक्नुमः इत्येवं स्थितिः यदि भवति तर्हि भवतः विषये तेषाम् अनादरः भवति, भवतः आदरं ते न कुर्वन्ति। अयम् अत्यन्तं सुलभः इति ते चिन्तयन्ति, तथा न करणीयम्। अस्तु, तर्हि किं करणीयम्? सर्वे वा पुनरुत्सृष्टाः। उत्सृष्टाः इत्युक्ते त्यक्ताः, प्रतिप्रेषिताः इत्युक्ते ये भवन्तं द्रष्टुम् इच्छन्ति ते सर्वेपि भवता प्रतिप्रेषिताः वा, एतदपि न करणीयम् इति। इदानीं यः कोऽपि भवन्तं द्रष्टुम् इच्छति चेत् सर्वथा भवतः दर्शनं न निराकरणीयम्। भवता सह मेलितुं तेषाम् अवसरः स्यात्, भवता सह सम्भाषितुं तेषाम् अवसरः स्यात्, तेषां दर्शनं सर्वथा न निराकरणीयम्। किन्तु यदा ते इच्छन्ति तदा ते भवता मेलितुं शक्नुवन्ति, भवता सम्भाषितुं शक्नुवन्ति इत्येवमपि न स्यात्। यदि भवतः दर्शनमेव प्राप्तुं ते न शक्नुवन्ति तर्हि ते कुपिताः भवन्ति, भवतः विषये तेषाम् आदरः एव न भवति। यदि यदा कदापि ते द्रष्टुं शक्नुवन्ति भवन्तं, तथापि भवतः विषये तेषाम् आदरः न भवति। तेन कारणेन अत्र कः मार्गः आश्रयणीयः भवता? मध्यम् एव अत्र कारणम्। मध्यम् इत्युक्ते मध्यममार्गः। ते भवता मेलितुं शक्नुयुः, किन्तु तत्र नियमानुसारं ते भवता मेलितुं शक्नुयुः। तत्र स्वेच्छया ते मेलितुं न शक्नुयुः, सर्वथा भवतः दर्शनं प्राप्तुं न शक्नुवन्ति इत्यपि स्थितिः न भवेत्। अतः तत्र मध्यमः मार्गः अनुसर्तव्यः। मध्यम् एव अत्र कारणम्। अत्र कारणम् इत्युक्ते अत्र प्रजानां यः सन्तोषः भवति तस्य सन्तोषस्य कारणं भवति मध्यममार्गस्य अनुसरणम् इत्येवम्।
कच्चिन्न सर्वे कर्मान्ताः प्रत्यक्षास्ते विशङ्कया सर्वे वा पुनरुत्सृष्टाः मध्यमेवात्र कारणम् कच्चिद्दुर्गाणि सर्वाणि धनधान्यायुधोदकैः यन्त्रैश्च प्रतिपूर्णानि तथा शिल्पिधनुर्धरैः। दुर्गाणि कथं सन्ति? दुर्गाणि इत्युक्ते फोर्ट इति, फोर्टिफिकेशन् इति यदस्ति तत् कथमस्ति तत्र दुर्गः इत्युक्ते नगरं परितः यः दुर्गः भवति अथवा यत् दुर्गम् इति नपुंसकलिङ्गे प्रयुक्तमस्ति। नगरं परितः यत् दुर्गमस्ति तत् कीदृशं भवेत्? धनधान्यायुधोदकैः प्रतिपूर्णानि। धनधान्य आयुध उदकैः। तत्र धनं भवेत्, धान्यं भवेत्, आयुधं भवेत्, उदकं भवेत्। एतत् सर्वम् अत्यन्तम् अपेक्षितम्। एतत् सर्वं सर्वदा सर्वेषु कालेषु पर्याप्तप्रमाणेन भवेत्। धनं पर्याप्तप्रमाणेन दुर्गे भवेत्, धान्यमपि पर्याप्तप्रमाणेन भवेत्। तत्र शिल्पं करोति इत्युक्ते तत्र शिलाद्वारा विग्रहादीनां निर्माणं करोति, भवननिर्माणं करोति, तादृशः शिल्पी भवति। किन्तु शिल्पी इति शब्दस्य कदाचित् अन्यस्मिन् अर्थे किञ्चित् व्यापकार्थेपि प्रयोगः, शिल्पी इति शब्दस्य प्रयोगः क्रियते। कः सः अर्थः इति चेत् कस्मिन्नपि अर्थे कुशलः, कस्मिंश्चित् कार्ये कुशलः इत्यर्थे। इत्युक्ते यस्य कस्मिंश्चित् कार्यविशेषे कौशलम् अस्ति, स्किल् इति यद् वदामः, तत् यस्य अस्ति सः शिल्पी इति। तत् कार्यं यत्किमपि भवितुमर्हति। तादृशाः शिल्पिनः तत्र भवेयुः। अपि च तादृशाः धनुर्धराः तत्र भवेयुः। एते सर्वे तत्र सन्ति खलु। अनन्तरम् आयस्ते विपुलः कच्चिदल्पतरो व्ययः अपात्रेषु न ते कच्चित् कोशो गच्छति राघव। आयस्ते विपुलः कच्चित्, तव आयः विपुलः अस्ति खलु। आयः इत्युक्ते आदायः। इत्युक्ते यत् सम्पादयति सः, यत् प्राप्नोति तत् अधिकमस्ति खलु, तत् विपुलम् अस्ति खलु। अपि च अल्पतरो व्ययः, आयः यः भवति तस्मात् अल्पतरः इत्युक्ते तस्मात् न्यूनः भवेत् व्ययः। अतः आयः अधिकः अस्ति खलु, तथैव व्ययः न्यूनः अस्ति खलु। अपात्रेषु न ते कच्चित् कोशो गच्छति राघव। तव कोशः, कोशः इत्युक्ते ट्रेजरी इति यदुच्यते तत्। तव कोशः अपात्रेषु न गच्छति खलु इत्युक्ते ये पात्राणि, ये जनाः तत्र धनं प्राप्तुं पात्राणि न सन्ति, तेषु धनस्य वितरणं न भवति खलु, कोशस्य वितरणं तेषु न भवति खलु। अतः अपात्रेषु धनस्य वितरणं न भवेत्। अपात्रेषु न ते कच्चित् कोशो गच्छति राघव। अनन्तरं देवतार्थे च पित्रर्थे ब्राह्मणाभ्यागतेषु च योधेषु मित्रवर्गेषु कच्चित् गच्छति ते व्ययः। तर्हि व्ययः कुत्र गच्छेत्? देवतार्थे, देवताकार्यनिमित्तं व्ययः भवेत्। पित्रर्थे, पितृकार्यनिमित्तं व्ययः भवेत्। ब्राह्मणाभ्यागतेषु च, ब्राह्मणानां हितार्थम् इत्युक्ते ये ज्ञानोपासकाः भवन्ति
अध्ययनम् अध्यापनं ये मुख्यरूपेण कुर्वन्ति तेषां निमित्तं तस्य व्ययः भवेत्। अभ्यागताः इत्युक्ते तत्र अन्यस्मात् प्रदेशात् आगताः ये भवन्ति तेषु व्ययः भवेत्। योधेषु, योधाः इत्युक्ते सैनिकाः, तेषु तस्य वितरणं करणीयं। मित्रवर्गेषु, मित्रवर्गः इत्युक्ते तत्र एतस्य व्यक्तिगतरूपेण एतस्य मित्राणि यानि सन्ति तानि मित्राणि उद्दिश्य न उच्यते अत्र। मित्रराजाः भवितुमर्हन्ति अथवा मित्राणि राजानः इति वा, समस्तपदं चेत् मित्रराजाः इति भवति। एवं मित्रराजाः ये सन्ति तेषु भवतः सम्पदः व्ययः भवति खलु, इत्युक्ते एतेषु सम्पदां व्ययः भवेत्। देवतानिमित्तं, पितृनिमित्तं, तथैव ब्राह्मणानां निमित्तं, अभ्यागतानां निमित्तं, योधानां निमित्तं, मित्राणां निमित्तं, एतेषां निमित्तं ते व्ययः गच्छति कच्चित्, एतेषां निमित्तं एतेषां कृते व्ययं कुर्वन्नस्ति खलु इति। कच्चिदार्योऽपि शुद्धात्मा क्षारितश्चापकर्मणा अदृष्टः शास्त्रकुशलैः न लोभात् बध्यते शुचिः। कदाचित् एवं कदाचित् भवितुमर्हति यस्य उपरि मिथ्या आरोपः कृतः। मिथ्या तत्र किं पदमस्ति? क्षारितः। अपकर्मणा क्षारितः। अपकर्म इत्युक्ते अनुचितं कर्म, अप्रशस्तं कर्म, अनुचितं कर्म एव अपकर्म। एवञ्च अपकर्मणा कश्चित् क्षारितः। क्षारितः इत्युक्ते मिथ्यापवादं प्राप्तवान्। तेन वस्तुतः तादृशं किमपि कर्म न कृतम्, अनुचितं किमपि कर्म तेन न कृतं, तथापि मिथ्या आरोपः कृतः तदुपरि, अथवा मिथ्यापवादः कृतः, मिथ्यापवादं सः प्राप्तवान्। क्षारितः इति शब्दस्य मिथ्यापवादग्रस्तः इत्यर्थः। वस्तुतः सः शुद्धात्मा, अपि च आर्यः। आर्यः इत्युक्ते सुसंस्कृतः इत्यर्थः। शुद्धात्मा इत्युक्ते तस्य अत्र आत्मन् इति शब्दस्य अन्तरङ्गम् इत्यर्थः। मनः अथवा अन्तरङ्गम् इति, यस्य मनः अथवा अन्तरङ्गं शुद्धं तादृशः शुद्धात्मा। सः अदृष्टः शास्त्रकुशलैः। शास्त्रकुशलैः अदृष्टः। अदृष्टः इत्युक्ते सः न दृष्टः इति न, तस्मिन् कोऽपि दोषः शास्त्रकारैः न दृष्टः। इत्युक्ते ये शास्त्रं सम्यक् जानन्ति, धर्मशास्त्रादिकं ये सम्यक् जानन्ति, धर्मशास्त्रं न्यायशास्त्रं वा ये सम्यक् जानन्ति, तैः एतस्मिन् कोऽपि दोषः न दृष्टः। अतः शास्त्रकुशलैः अदृष्टः। तादृशः लोभात् पुनः शुचिः। शुचिः इत्युक्ते शुद्धः, न तु भ्रष्टः, अपि तु शुद्धः एव अस्ति। सः लोभात् न बध्यते खलु। लोभवशात् इत्युक्ते केनापि लोभेन तस्य बन्धनं न क्रियते खलु। इत्युक्ते एतादृशं कदापि न भवेत्। यः वस्तुतः शुद्धात्मा अस्ति, आर्यः इत्युक्ते सुसंस्कृतः अस्ति, सः कदाचित् अन्येन मिथ्या आरोपितः, तदुपरि केनचित् मिथ्यारोपः कृतः, मिथ्यापवादः कृतः, किन्तु वस्तुतः सः शुचिः उत्तमः। अतः केनापि लोभकारणेन तादृशस्य बन्धनं न क्रियते खलु, तादृशः न बध्यते खलु इति पृच्छति। कच्चिदार्योऽपि शुद्धात्मा क्षारितश्चापकर्मणा अदृष्टः शास्त्रकुशलैः न लोभात् बध्यते शुचिः। अनन्तरं गृहीतश्चैव पृष्टश्च काले दृष्टः स कारणः
कच्चिन्नमुच्यते चोरः धनलोभात् नरर्षभ. Just listening. చూసి నేర్చుకుని రాసుకునేందుకైతే ఐ టు జస్ట్ సిట్ అండ్ కుదరట్లేదు. ఐ వాస్ లిస్నింగ్ టు ద లెసన్. అంత నాకు ఈ టైంలో కుదరదు కదా, డిన్నర్ టైం. వాళ్ళేమిటో ఇద్దరే పెట్టుకున్నారు. अस्तु, एकक्षणं तिष्ठन्तु. अस्तु. गृहीतश्चैव पृष्टश्च काले दृष्टः सकारणः. गृहीतः इत्युक्ते अत्र चोरस्य विषये उच्यते. कश्चित् चोरः, सः गृहीतः, पुनः पृष्टः. पृष्टः इत्युक्ते तस्य विचारणं कृतं, तत्र एन्क्वैरी इति यदुच्यते तत्सर्वं कृतं. काले दृष्टः सकारणः इत्युक्ते रेड् हैण्डेड् इति वदन्ति खलु, तथा सः गृहीतः, तथा सः दृष्टः इत्युक्ते चौर्यं कुर्वन् सः अन्यैः दृष्टः. तादृशः चोरः धनलोभात् भवता न मुच्यते खलु. तादृशस्य चोरस्य मोचनं न करोति खलु. इत्युक्ते तादृशः चोरः बन्धनीयः, तस्य बन्धनम् अवश्यं करणीयं. कदाचित् धनलोभात् तस्य मोचनं क्रियते चेत् धनं प्राप्यते इत्येवं एतेन लोभेन तस्य मोचनं न क्रियते खलु. हे नरर्षभ, नरर्षभ इति अत्र भरतमुद्दिश्य सम्बोधनम्. नरर्षभ इत्युक्ते नरश्रेष्ठ इति. नाम तात्पर्यं कोऽपि अपराधी, न केवलं चोरः. चोरः इति अत्र उपलक्षणम्. इत्युक्ते तत्र विविधेषु अपराधेषु कमपि एकम् अपराधं स्वीकृत्य अत्र उदाहरणरूपेण उक्तं, यः कोऽपि अपराधी भवितुमर्हति. विचारणं कृतं, तथैव तस्य अपराधं कुर्वन् सः गृहीतः, सः दृष्टः अन्यैः. तादृशः अवश्यं बन्धनीयः, न कदापि सः मोचनीयः. धनलोभात् तस्य मोचनं न करणीयम् इति अत्र तात्पर्यम्. अनन्तरं व्यसने कच्चिदाढ्यस्य दुर्बलस्य च राघव अर्थं विरागाः पश्यन्ति तवामात्या बहुश्रुताः. व्यसने कच्चित् आढ्यस्य दुर्बलस्य च राघव अर्थं विरागाः पश्यन्ति तवामात्याः बहुश्रुताः. तव अमात्याः, तव मन्त्रिणः बहुश्रुताः. बहुश्रुताः इत्युक्ते बहून् विषयान् जानन्तः, बहुषु विषयेषु तज्ञाः, बहुषु विषयेषु विद्वांसः, पण्डिताः, ज्ञातारः, वेत्तारः. तादृशाः तव अमात्याः आढ्यस्य दुर्बलस्य च अर्थं विरागाः पश्यन्ति खलु. आढ्यस्य धनं तथैव दुर्बलस्य धनम्, एतद्वयमपि समानतया. विरागाः इत्युक्ते तत्र रागं विना. रागः इत्युक्ते तत्र अत्र तु रागः इति शब्दस्य तत्र यत् बयास् इति यद् वदन्ति, सोऽपि अर्थः स्वीकर्तुं शक्यते. अथवा अत्र रागः इति शब्दस्य लोभः अथवा स्वार्थम् इत्यपि अर्थः स्वीकर्तुं शक्यते. इत्युक्ते स्वार्थेन विना, लोभेन विना आढ्यस्य इत्युक्ते धनिकस्य, तथैव दुर्बलस्य इत्युक्ते कश्चित् दरिद्रः अथवा
आर्थिकदृष्ट्या दुर्बलः तादृशस्य धनं तथैव आढ्यस्य धनं धनिकस्य धनम् एतद्वयमपि भवतः मन्त्रिणः विरागाः सन्तः पश्यन्ति खलु इत्युक्ते कदा एतत् व्यसने तत्र आरम्भे उक्तं व्यसने इति व्यसने इत्युक्ते सङ्कटकाले आपत्काले व्यसनम् इत्युक्ते आपत्कालः सङ्कटकालः इत्यर्थः यदा आपत्कालः भवति तदानीं केवलं धनिकानां साहाय्यं कुर्वन्ति वा तथा न करणीयं धनिकानां तथैव दुर्बलानां एतेषां सर्वेषामपि अर्थं समानतया पश्येयुः भवतः मन्त्रिणः व्यसने कच्चिदाढ्यस्य दुर्बलस्य च राघव अर्थं विरागाः पश्यन्ति तवामात्या बहुश्रुताः यानि मिथ्याभिषस्तानां पतन्त्यश्रूणि राघव तानि पुत्रपशून् घ्नन्ति प्रीत्यर्थम् अनुशासतः यानि मिथ्याभिषस्तानां मिथ्याभिषस्ताः तत्र अभिषस्तम् इत्यस्य अभिषप्तम् इत्येव तात्पर्यमत्र तत्र शपते इति यत् क्रियापदमस्ति तस्य शप्तं शप्तः इति क्तप्रत्ययान्तं रूपं शंसति इत्यस्य शस्तम् इति अतः अभिशंसति इत्यस्य अभिशस्तम् अथवा अभिशस्तः इति क्तप्रत्ययान्तं रूपं तात्पर्यं समानम् अभिशप्ताः इत्युक्ते अपवादग्रस्ताः इति एवञ्च मिथ्याभिशस्ताः इत्युक्ते मिथ्यापवादग्रस्ताः ये सन्ति तेषां यदि अश्रूणि पतन्ति इत्युक्ते दुःखेन ते यदि तत्र अश्रूणि पातयन्ति तर्हि तेषां यानि अश्रूणि पतन्ति तानि किं कुर्वन्ति पुत्रपशून् घ्नन्ति कस्य राज्ञः पुत्रान् पशूंश्च इत्युक्ते राज्ञः ये परिवारजनाः ये सन्ति विशिष्य पत्न्यः पुत्राश्च तथैव तेषां पशवः एतान् सर्वान् घ्नन्ति घ्नन्ति इत्युक्ते नाशयन्ति घ्नन्ति इति हन्ति हतः घ्नन्ति इति हनधातुः तस्य बहुवचनरूपम् कीदृशं राजानं हन्ति प्रीत्यर्थम् अनुशासतः अत्र प्रीतिः इत्यस्य स्वार्थम् इत्यर्थः तव प्रीत्यर्थम् इत्युक्ते स्वार्थनिमित्तम् इति स्वार्थनिमित्तं यः शासनं करोति तादृशस्य राज्ञः पुत्रान् पशूंश्च नाशयन्ति कानि एतेषाम् अश्रूणि येषामुपरि मिथ्यापवादः कृतः तेषाम् अश्रूणि राज्ञः स्वार्थनिमित्तं यः शासनं करोति तादृशस्य राज्ञः पुत्रान् पशूंश्च नाशयन्ति यानि मिथ्याभिषस्तानां पतन्त्यश्रूणि राघव तानि पुत्रपशून् घ्नन्ति प्रीत्यर्थमनुशासतः कच्चिद्वृद्धांश्च बालांश्च वैद्यान् मुख्यांश्च राघव दानेन मनसा वाचा त्रिभिरेतैर्बुभूषसे कच्चित् वृद्धांश्च बालांश्च वैद्यान् मुख्यांश्च राघव वृद्धाः इत्युक्ते तत्र वृद्धाः बहुभिः प्रकारैः भवितुमर्हन्ति ज्ञानेन वृद्धाः वयसा वृद्धाः एवं सर्वैः प्रकारैः ये वृद्धाः सन्ति तथैव बालाः ये सन्ति वैद्याः अपि च मुख्याः इत्युक्ते तत्र कदाचित् एकैकस्यापि समुदायस्य मुख्याः भवितुमर्हन्ति विविधानां वृत्तीनां मुख्याः भवितुमर्हन्ति एवं समाजे तत्र
बहुविधाः मुख्याः भवन्ति, प्रमुखाः भवन्ति। तान् भवान् दानेन मनसा वाचा एतैः त्रिभिः दानेन इत्युक्ते यत्र दानम् उचितं भवति तत्र दानेन, तथैव मनसा, मनसा इत्युक्ते अन्तरङ्गेण, इत्युक्ते तेषां तैः सह सौहार्देन, वाचा इत्युक्ते वचनैः, प्रियवचनैः, तान् बुभूषसे, बुभूष तत्र एतत् बुभूषति इति यत् क्रियापदम् अस्ति, वस्तुतः बुभूषति इति भवति लौकिकसंस्कृते, पाणिनीयसंस्कृते। बुभूषते इत्येतत् आत्मनेपदिरूपम् आर्षं भवति, इत्युक्ते ऋषिप्रयुक्तं, ऋषीणां प्रयोगः एषः। इत्युक्ते भवितुमिच्छति इति वस्तुतः अर्थः। बुभूषति इति शब्दस्य वस्तुतः भवितुमिच्छति इति, यथा कर्तुमिच्छति चिकीर्षति, गन्तुमिच्छति जिगमिषति, द्रष्टुमिच्छति दिदृक्षते, इत्येवं रीत्या भवितुम् इच्छति बुभूषति इति। किन्तु अत्र तु प्राप्तुमिच्छति इति व्याख्याने अर्थः दत्तः। तर्हि किम् एतान् सर्वान् भवान् दानेन प्राप्नोति खलु, मनसा प्राप्नोति खलु, वाचा प्राप्नोति खलु, अथवा वचसा प्राप्नोति खलु। प्राप्नोति खलु इत्युक्ते एतेषां नैकट्यं सम्पादयति खलु, एतान् आत्मीयान् करोति खलु। इत्युक्ते भवता वृद्धाः भवता आत्मीयाः कर्तव्याः, बालाः भवता आत्मीयाः कर्तव्याः, वैद्याः भवता आत्मीयाः कर्तव्याः, प्रमुखाः ग्रामप्रमुखाः ये सन्ति ते भवता आत्मीयाः कर्तव्याः। एतत् सर्वं भवान् कुर्वन् अस्ति खलु। कच्चित् वृद्धांश्च बालांश्च वैद्यान् मुख्यांश्च राघव दानेन मनसा वाचा त्रिभिरेतैर्बुभूषसे। कच्चित् गुरूंश्च वृद्धांश्च तापसान् देवतातिथीन् चैत्यांश्च सर्वान् सिद्धार्थान् मंत्र ब्राह्मणांश्च नमस्यसि। कच्चित् गुरूंश्च वृद्धांश्च इत्युक्ते एतेषां सर्वेषामपि भवान् एतान् सर्वान् भवान् नमस्यति खलु। नमस्यति इत्युक्ते एतेषां नमस्कारं करोति खलु इति। गुरूंश्च केषां नमस्कारः कर्तव्यः? गुरूणां। गुरून् नमस्यति खलु। वृद्धान्, अत्र पुनः वृद्धाः इत्युक्ते वयोवृद्धाः भवितुमर्हति, अनुभवेन वृद्धाः भवितुमर्हन्ति, तथैव ज्ञानेन वृद्धाः भवितुमर्हन्ति, तपसा वृद्धाः भवितुमर्हन्ति। एवं वृद्धत्वं बहुभिः प्रकारैः भवितुमर्हति। एवञ्च ये वृद्धाः सन्ति तान् नमस्यति खलु। तापसान्, तापसाः इत्युक्ते तपस्विनः। देवतातिथीन्, देवताः, तत्र देवतातिथीन् इति समस्तपदरूपेण उक्तं। देवताः अतिथयश्च देवतातिथयः तान् देवतातिथीन् इत्यपि तत्र विग्रहवाक्यं भवितुमर्हति। तथैव देवताः एव अतिथयः अथवा देवतास्वरूपाः अतिथयः, देवतातिथयः इत्यपि तत्र भवितुमर्हति। इत्युक्ते देवतास्वरूपाः अतिथयः तान् नमस्यति खलु। चैत्यान्, चैत्यशब्दस्य तत्र यज्ञः इत्यपि अर्थः अस्ति, पुनः देवस्थानम् इत्यपि अर्थः अस्ति। एतेषाम् इत्युक्ते यत् पूजास्थानं, संक्षेपेण वक्तव्यं चेत् पूजास्थानं, यत्र धार्मिककार्यं क्रियते तादृशं स्थानं, तत् नमस्यति खलु। पुनः चैत्यांश्च सर्वान् सिद्धार्थान्, सिद्धार्थाः इत्युक्ते यैः अर्थाः सिद्धाः,
इत्युक्ते आत्मज्ञानिनः इति वक्तुं शक्यते। ये परमोच्चां स्थितिं प्राप्तवन्तः तादृशाः। तपसा ये अत्युच्चां स्थितिं प्राप्तवन्तः तादृशाः। पुनः ब्राह्मणाः इत्युक्ते यथा मया तदा उक्तं ये ज्ञानोपासकाः ते तादृशाः। तादृशान् नमस्यति खलु इति। तादृशानां नमस्कारं कुरु, भवान् करोति खलु। तत्र नमस्यति इत्येतत् भविष्यत्काले नास्ति, वर्तमानकाले एव अस्ति, लट्लकारे एव अस्ति। नमः इति यत् नामपदमस्ति तस्मात् नामपदात् नमस्यति इत्येतत् क्रियापदं निष्पन्नम्। तत्र नामधातुः इति उच्यते संस्कृते। इत्युक्ते नामपदात् निर्मितं क्रियापदं नमस्यति। तर्हि एतस्य भविष्यत्काले किं भवति? तत्र कदाचित् नमंस्यति इति कदाचित् स्यात्, द्रष्टव्यम्। किं स्यादिति इदानीमेव मम मनसि प्रश्नः आगतः, दृष्ट्वा वदिष्यामि। इत्येवं रामः भरतं पृच्छति। अस्तु, अग्रिमश्लोकान् अग्रिमसप्ताहे पश्यामः। अत्र इदानीं एतावत्सु श्लोकेषु सन्देहाः सन्ति चेत् कृपया पृच्छन्तु। महोदय, एतद् नागवनम् इति उक्तं खलु, तत्र किं सामान्यतः अस्माकं तु सर्पसेव वनम् इति सत्यं सत्यं। नागवनम् इति सामान्यतः इदानीं सर्पवनम् इत्यस्मिन् अर्थे प्रसिद्धतया प्रयोगं कुर्वन्ति, किन्तु प्राचीनकाले तत्र विशिष्य राजानः ये सन्ति तैः गजाः पालनीयाः। तेषां गजानां कृते विशेषरूपेण निर्मितम् अरण्यम्। अस्तु, किमर्थं नाग इति हस्तिनः कृते उपयोगं कुर्वन्ति इति चिन्तयामः चेत् तस्य शुण्डः सर्पः एव भवति खलु? न अगः किं महोदय? अगः मने अगः पर्वतः अस्ति खलु, न अगः। न अगः। अस्तु न इत्युक्ते न तथा वयं तस्य व्युत्पत्तिम् एवं कथञ्चित् कल्पयितुं शक्नुमः, किन्तु नागः इति तत्र गजः इत्यस्मिन् अर्थे रूढः कश्चन शब्दः। यथा नागः इति सर्पः इत्यर्थे यथा रूढः, तथैव गजः इत्यर्थेपि रूढः। अस्तु अस्तु, अस्माकं रूढिः नास्ति तदा। इत्युक्ते संस्कृतसाहित्ये तु गजः इत्यस्मिन् अर्थे नागः इत्यस्य प्रयोगः अतीव प्रचुरतया क्रियते। आमामां सत्यं। साहित्ये तु प्रचुरतया प्रयोगः क्रियते। अस्माकं प्रादेशिकभाषासु नागः इत्यस्य केवलं सर्पः इत्यस्मिन् अर्थे प्रयोगः क्रियते, न तु गजः इत्यर्थे। किन्तु संस्कृतसाहित्ये तु नागः इत्यस्य गजः इत्यस्मिन् अर्थे अपि प्रयोगः क्रियते। अस्तु महोदय, पुनः श्रद्धदास्यासाम् एतस्य किञ्चित् सन्धिं विच्छेदनं करोति वा? श्रद्धदास्यासाम्। श्रद्धधासि आसाम् इति। आसाम्। श्रद्धधासि इति तत्र क्रियापदं तत्र मध्यमपुरुषे एकवचने अस्ति, अतः श्रद्धधासि इति। श्रद्धधाति इति प्रथमपुरुषे एकवचने स्यात्, मध्यमपुरुषे श्रद्धधाति, अनन्तरम् आसाम् इति। आसाम् षष्ठीबहुवचनम्। अस्तु, पुनः मिथ्याभिशस्तानां तत्रापि विच्छेदनं कथं? मिथ्या अभिशस्तानाम्। मिथ्या अभिशस्तानाम्। अस्तु अस्तु अस्तु। आमां, मिथ्या अभिशस्तानाम्।
अनन्तरं पुनः चैत्यः इत्युक्ते यज्ञः हा। अथवा देवालयः इति भवान् उक्तवान्। आम् तत्र एवमपि वदन्ति चैत्याः नवपल्लवान् प्राप्नोति इति कारणतः चैत्रः, अतः चैत्रमासः इति। तदपि सत्यं वा? न तथा अनेके अर्थाः एकस्य शब्दस्य भवितुमर्हन्ति, अतः भवत्या उक्तः अर्थः भवितुमेव नार्हति इति अहं वक्तुं न शक्नोमि। किन्तु सामान्यतः तत्र देवस्थानमुद्दिश्य अथवा यज्ञमुद्दिश्य चैत्यशब्दस्य प्रयोगः सामान्यतः क्रियते। भवत्या उक्तः अर्थः अस्ति वा इति अहं तस्मिन् अर्थे प्रयोगं न श्रुतवान् अहम्। एवम्, अस्तु महोदय। पुनः अतिथिः अभ्यागतः, एतद् द्वयमपि अत्र उपयोगं कृतमस्ति। तयोर्मध्ये भेदः अपि कृपया बोधयतु। तस्य अभ्यागतः अतिथिः। अभ्यागत तत्र वस्तुतः अतिथिः इत्युक्ते यः अनाहूतः, यः आगच्छति सः अतिथिः इत्युक्ते अस्माभिः न आहूतः, तत्र आकस्मिकतया आगतः। अस्तु। इत्युक्ते तस्य आगमनं वयं न जानीमः, तथा आगतः अतिथिः भवति। अभ्यागतः इत्युक्ते अस्माभिः आहूतः, इत्युक्ते सः आगच्छति इति वयं जानीमः, वयमेव आहूतवन्तः, तादृशः अभ्यागतः। अस्तु, तदा यदा वयं किमपि कार्यक्रमार्थम् आह्वानं कुर्मः तदा सः अभ्यागतः एव भवति खलु, अतिथिः न भवति। सः वस्तुतः अभ्यागतः भवति। अस्तु, पुनः अत्र शिल्पी इति पदमस्ति खलु। आम्, तस्य अर्थ अभियन्ता इत्यर्थे स्वीकर्तुं शक्नुमः वा? वस्तुतः शिल्पी इति शब्दः एकं तु शिल्पी इत्यस्य शिलायाः कार्यं ये कुर्वन्ति ते शिल्पिनः इति एकः अर्थः शिल्पी इत्यस्य। शिलानिर्मितं कार्यं यत्किमपि भवितुमर्हति, विग्रहनिर्माणं भवितुमर्हति, भवननिर्माणं भवितुमर्हति, तत्र शिलानिर्मितं यत् भवितुमर्हति तत् सर्वमपि। अतः तस्मिन् अर्थे शिल्पी इति एकः प्रयोगः। शिल्पी इत्यस्य अन्योऽर्थः भवति कुशलकर्मी इति वयं प्रादेशिकभाषासु वदामः खलु। इत्युक्ते कस्मिन्नपि कार्ये कौशलं यस्य भवति तादृशं तत्र क्राफ्ट् इति आङ्ग्लभाषायां वदन्ति। इत्युक्ते स्किल्ड् इत्युक्ते कस्मिन्नपि कार्ये यस्य स्किल् अस्ति तादृशः। अस्तु, अनन्तरं कर्मकराणां कृते कर्मान्ताः इति प्रयोगः किमर्थम्, अन्ताः इति किमर्थम् इति? तत्र व्युत्पत्तिः का इति अहमपि न जानामि, द्रष्टव्यम्। अस्तु अस्तु महोदय, एतावदेव, धन्यवादः महोदय। ततः पूर्वम् एकं तत्र जयश्री भगिन्या उक्तं नागः इत्यस्य न अगः इति। तत्र नागः इत्यस्य न अगः इति एवं वस्तुतः भवितुं नार्हति। किमर्थम् इत्युक्ते न अगः इत्यस्ति चेत् अनगः इति भवति तत्र समस्तपदम्। ओके। अतः बृहत् अस्ति खलु गजः, अगः पर्वतः सदृशम् अस्ति। न तथा कोऽपि नियमः नास्ति। ओके, मे बी राङ्ग्। यतोहि तत्र सर्पः इत्यस्मिन् अर्थे नागः इत्यस्ति खलु। अतः एते सर्वेपि शब्दाः रूढ्या स्वीकरणीयाः। रूढी इत्युक्ते तत्र व्युत्पत्त्या प्राप्यमाणाः अर्थाः न, अपि तु नागः इति शब्दस्य तस्मिन् अर्थे रूढिः इत्येवम्। अस्तु, विजया भगिनी किमपि पृष्टुमुद्युक्ता आसीत्। विजया भगिनी वा राधा भगिनी वा? मम नाम राधा। मम प्रश्नं तु अत्र आढ्यस्य शब्दस्य भवान् धनिक इति अर्थम् उक्तवान्।
अत्र आड्य तस्य शब्दस्य किं फोर्मोस्ट बेस्ट एवमपि अर्थमस्ति किल आड्य ब्राह्मण आड्यः सैनिकः एवमपि भवति किल वस्तुतः आढ्यः इति शब्दस्य सम्पदायुक्तः इति अर्थः इत्युक्ते यः सम्पदायुक्तः तत्र सम्पत् या कापि भवितुमर्हति कदाचित् तस्य बलमपि भवितुमर्हति तस्य ज्ञानमपि भवितुमर्हति किन्तु सामान्यतः अत्र इदानीं तस्य अर्थम् इति वदन्ति खलु तत्र अर्थः इत्युक्ते तत्र तस्य वस्तु अथवा तस्य धनम् इति तत् सम्बद्धतया पश्यामः चेत् कश्चित् धनिकः इति अथवा अत्र सामान्यरूपेण बलवान् इत्यपि अर्थः स्वीकर्तुं शक्यते यथा इदानीं उन्नते स्थाने अस्ति उन्नते पदे अस्ति अथवा तस्य कश्चन अधिकारः अस्ति एवमपि अर्थमस्ति एवमपि अर्थः भवितुमर्हति आढ्यः इति आहत्य आढ्यः इति शब्दस्य सम्पदायुक्तः इति तत्र सम्पत् का इति चेत् या कापि भवितुमर्हति अस्तु अस्तु अनन्तरम् अत्र अतिथि शब्दस्य यः तिथि विना आगच्छति सः अतिथि एवमपि वक्तुं शक्यं किल तत्र अतिथि इति शब्दस्य व्युत्पत्तिं बहुभिः प्रकारैः वदन्ति अतति न तिष्ठति इति अतिथिः इति वदन्ति न तिथिः यस्य सः अतिथिः इति वदन्ति एवं तत्र बहुभिः प्रकारैः तस्य व्युत्पत्तिं वदन्ति सामान्यरूपेण तु तत्र न तिथिः यस्य सः इत्युक्ते यस्य कश्चन समयः इति इत्युक्ते निर्दिष्टे समये सः आगच्छति इति न यदा कदापि आगन्तुम् अर्हति इत्युक्ते तस्य आगमनम् अनिरीक्षितम् इत्येवम् अतति न तिष्ठति इति अतिथिः इति इत्युक्ते तत्र सः अतति इत्युक्ते अत सातत्यगमने इत्युक्ते सर्वदा सञ्चरति एकत्र न तिष्ठति इत्युक्ते सः आगच्छति भोजनं कृत्वा गच्छति तावदेव तत्र न तिष्ठति इत्येवमपि अर्थः तस्य व्युत्पत्त्या प्राप्यते किन्तु तत्र व्युत्पत्त्या प्राप्यमाणः अर्थः तत्र मुख्यः नास्ति रूढ्या यः कश्चित् तत्र अनिरीक्षिततया प्राप्यते अनिरीक्षिततया यः प्राप्नोति तादृशः अतिथिः इति भवितुमर्हति अस्तु धन्यवादः धन्यवादः वदतु क्षरितः शब्द 53 श्लोके अस्ति कः शब्दः क्षरितः इति क्षरितः क्षम्यताम् कस्मात् धातोः अवगच्छति क्षरितः अहं मन्ये क्षरति इति अस्मात् धातोः अवगच्छति परन्तु क्षरति धातु श्रीसरति अर्थम् अस्ति सरति इति भिन्नमस्ति तत्र क्षर इत्येव धातुः अस्ति क्षरति तत्र तस्य अर्थः कः तत्र धातुपाठे कः अर्थः उक्तः इति न स्मरामि क्षरति क्षरतः क्षरन्ति इत्येवं तस्य रूपाणि भवन्ति तस्य निजन्तरूपं क्षारयति इति तस्य तत्प्रत्ययान्तं रूपं क्षारितः इति किन्तु क्षारितः इत्यस्य अत्र तत्र व्याख्याने अमरकोशस्यापि एकं वाक्यमुक्तं क्षारितः इत्युक्ते मिथ्याभिशप्तः इत्युक्ते मिथ्यापवादं यः प्राप्तवान् तादृशः इति तस्मिन् अर्थे क्षारितः इति शब्दः धन्यवादः महोदय विजया भगिनी किमपि प्रष्टुमिच्छति स्म इति मन्ये
न महोदय, किमपि नास्ति, सर्वे पृष्टवन्तः, पृष्टवत्यः। अस्तु। प्रतिमा भगिनी किमपि प्रष्टुमिच्छति? ಇಲ್ಲ ಎಂತದೂ ಇಲ್ಲ. हा क्षर सञ्चलने एकः धातुः अस्ति, तदेव वा? निजन्ते फार्म् क्षारयति? न, तत्र धातुपाठे द्रष्टव्यः, तत्र कदाचित् भ्वादिगणे क्षर सञ्चलने भ्वादिगणे कर्मकः। दशमगणे किमस्ति? क्षर सञ्चलने भ्वादिगण, निजन्ते रूपं क्षारयति। हा, निजन्तरूपं तु तस्यापि क्षारयति इत्येव। न, तत्र दशमगणे कोऽपि अन्यः धातुः अस्ति वा? न तत्र क्षर इति तदेव, क्षरति इति यत् प्रसिद्धमस्ति क्रियापदं, तस्यैव क्रियापदस्य निजन्तरूपमेतत्। निजन्तस्य तप्रत्ययान्तं रूपं क्षारितः इति। But English meaning to flow, to ooze, to drip. क्षर सञ्चलने न, तत्र इदानीम् अत्र अस्मिन् श्लोके तु क्षारितः इत्यस्य तु अर्थः भिन्नः एव। क्षारितः इत्यस्य मिथ्यापवादं प्राप्तवान् इत्येव अर्थः अत्र। तत्र धातुपाठे यः कोऽपि अर्थः भवतु, तेन अत्र कोऽपि सम्बन्धः नास्ति। क्षम्यतां, मुनि विलियम्स् कोश अन्त अस्ति, क्षर धातु टु फ्लो स्ट्रीम्, परन्तु अपि ते वदन्ति टु fall, to from, be deprived of, be deprived. अहं तत्र एकवारं दृष्ट्वा वदामि। तत्र धातुपाठे तत्र अहम् एकवारं परिशीलनं कृत्वा वदामि। तत्र कति धातवः भवितुमर्हन्ति, कतीनां धातूनां क्षारितः इति रूपं भवितुमर्हति इत्यपि एकवारं दृष्ट्वा वदामि अहम्। कदाचित् अनेके धातवः भवन्ति, सदृशाः अनेके धातवः भवन्ति, दृष्ट्वा वदिष्यामि। धन्यवादः। महोदय, अत्र किमर्थं रामः भरतम् एवं कच्चित् दुर्गाणि सर्वाणि धनधान्ययुधोदकैः यन्त्रैश्च प्रतिपूर्णानि तथा शिल्पिधनुर्धरैः इति पृच्छति इत्युक्ते इदानीं 15 दिनानि अपि न अतीतानि, तथापि सः एवं सर्वं सः कथं कर्तुं शक्नोति इत्युक्ते सः यथा पूर्वमासीत् तथैव पालनं करोति, तावदेव खलु। इदानीं सः वस्तुतः यद्यपि प्रश्नं पृच्छन् अस्ति, तथापि एतत् सर्वं भवता करणीयम् इति वदन् अस्ति। तदेव तात्पर्यः खलु। आमामां सत्यम्। अस्तु, सः एवं करोतु इति डैरेक्ट् न वदति, साक्षात् न वदति, प्रश्नरूपेण पृच्छति। इत्युक्ते तत्र अयोध्यायां स्थितिः कीदृशी अस्ति, जनाः कथं सन्ति, प्रजाः कथं सन्ति इति तद्विषये तस्य चिन्ता आसीत् इति मन्ये। अतः सः एतत् सर्वं भवान् कुर्वन् अस्ति खलु इति भरतं वदति, इत्युक्ते एतत् सर्वं भवता करणीयम् इति तात्पर्यं तत्र। अस्तु अस्तु, तदेव। अस्तु अस्तु। अस्तु, तर्हि शान्तिमन्त्रेण अहं समापयामि। इतोपि प्रश्नाः सन्ति चेत् अग्रिमकक्षायामपि प्रष्टुं शक्नुवन्ति। सर्वे भवन्तु सुखिनः, सर्वे सन्तु निरामयाः,
सर्वे भद्राणि पश्यन्तु मा कश्चित् दुःखभाग् भवेत्। ॐ शान्तिः शान्तिः शान्तिः। धन्यवादः। धन्यवादः। धन्यवादः महोदय, पुनर्मिलामः। धन्यवादः। शुभरात्रि। शुभरात्रिः। धन्यवादः। धन्यवादः महोदय। शुभरात्रि। धन्यवादः। शुभरात्रिः। धन्यवादः महोदय। धन्यवादः।